ऐं अर्हं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो रते भगवते श्रीमते। ॐ ह्रीं त्रौं मं पापं खण्डे खण्डे जहि जहि दह दह पच पच पाचय पाचय। ॐ नमो अर्हं झं ह्रीं श्रीं हं सं झं वं ह्राः ह्यः सः क्षां क्षीं क्षूं क्षीं क्षैं क्षूं क्षं क्षः श्रीं ह्रां ह्रीं ह्रूं ह्रीं ह्रैं ह्रूं ह्रौं ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो रते भगवते श्रीमते। ठः ठः श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। सर्वकार्य सिद्ध्यर्थं सर्वविघ्न निवारणार्थं श्रीमद्भगवद् सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। श्री शांति भट्टारक पाद पद्म प्रसादात् सद्धर्म श्री बलायुरारोग्य वृद्धिरस्तु सद्धर्म शशिष वर्गा प्रसीदन्तु नः। ॐ विश्वालय श्री वर्धमान पर्यन्ताश्चतुर्विंशदन्तु भगवन्तः सर्वज्ञः परम मंगलनाम देया। इहामुत्र च सिद्धिं तन्वन्तु सद्धर्मकार्येषु इहामुत्र च सिद्धिं प्रयच्छन्तु नः। ॐ नमो रति भगवते श्रीमते श्रीमत्पार्श्वतीर्थंकराय श्रीमद्रत्नत्रय रूपाय रुद्रतेजमूर्तये नमः। श्री शान्तिनाथाय तेजमूर्तये प्रभामंडल मंडिताय द्वादश गुण सहिताय अनंत चतुष्टय सहिताय समोषण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोष रहिताय षट्चत्वारिंशत् गुण संयुक्ताय परमेष्टि पवित्राय सम्यक ज्ञानाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमहिताय अनंत संसार चक्र परमर्दनाय अनंत ज्ञान दर्शन वीर सुखास्पदाय त्रैलोक वशंकराय सत्य ज्ञानाय सत्य ब्रह्मणे मृत्फणामंडल मंडिताय ऋषि यारिका श्रावक श्राविका प्रमुख शत्रु संगोप विनाशनाय आदि कर्म क्षयंकराय अजराय अव्वाय अस्माकं श्रेष्ठि श्रीमान रविकांत जैन जी सा परिवार श्रेष्ठि श्रीमान गौरव जैन जी रजनी जैन जी मेरू जैन जी सा परिवार श्रेष्ठि श्रीमान अक्षय जैन जी सा परिवार श्रेष्ठि श्रीमान अभिषेक जैन पार्श्व जी सा परिवार श्रेष्ठि श्रीमती मंजू जी सा परिवार श्रेष्ठि श्रीमती सविता जी सा परिवार समस्त उपस्थित ज्ञानदानम गुरुकुल सा परिवार एवं संस्थानम अवदानम समस्त संयुक्त सा परिवार समस्त देखने वाले सुनने वाले पढ़ने वाले अभिषेक शांति धारा करने वाले अनुमोदना करने वाले सा परिवार एवं सकल दिगंबर जैन समाज सा परिवार एवं प्राणी मात्र सा परिवार सर्वव्याधिंगिरन्तु व्याधिंगिरन्तु व्याधिंगिरन्तु। श्री जिनाभिषेक पूजन प्रसादात् सर्वसेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनं भवतु भवतु भवतु। ओम नमो रते भगवती प्रक्षीणाशेष दोष कल्मषाय दिव्य तेजोमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रणाशनाय सर्वरोगाप मृत्यु विनाशनाय सर्व प्रकृत क्षुद्रोपद्रव विनाशनाय सर्वारिष्ट शांतिकराय ओम ह्रां ह्रीं ह्रूं ह्रौं ह्रा अस्या उषा नमः। मम सर्वज्ञ शांतिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। अभिषेक कार्य का समामं छिन्दि।